परतत्त्वे सदा लीनो रामकृष्ण समाज्ञया यो धर्मस्थापनरतो वीरेशं तं नमाम्यहम् वीरेशं तं नमाम्यहम्। गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। हौದು. संक्षेप सिद्धान्तलेशसङ्ग्रहे इदानीं कर्मणां कुत्र उपयोगः इति विषयः निरूपितः। तदनन्तरं अ, कर्मणां विद्यार्थत्वम् अस्ति इत्यपि तत्र निर्धारितम्। इदानीं केषां कर्मणां विद्यार्थत्वम् इति विचारावसरे प्रथमतः आश्रमकर्मणामेव नाम तत्तद् ब्रह्मचर्यादि आश्रमकर्मणामेव विनियोगः इति प्रथमः पक्षः आगतः। तदनन्तरम् अनाश्रमिकर्मणामपि अस्ति विद्योपयोगः। नाम विधुराद्यनुष्ठित सन्ध्यावन्दनजपादि कर्मणामपि विद्यार्थत्वम् अस्त्येव इति विषयः निर्धारितः। नाम एवञ्च नित्यानामेव कर्मणां विद्यार्थत्वं काम्यानां कर्मणां नास्ति इति एकः पक्षः। कल्पतरूक्तः पक्षः अयम्। इदानीं संक्षेपशारीरकाः एवं वदन्ति नाम तदनुसारिणः। संक्षेपशारीरके तु नित्यानां काम्यानां च कर्मणां विनियोगः उक्तः यज्ञादिशब्दाविशेषात्। इदानीं तत्र विनियोजकं वाक्यम् अस्माभिः ग्राह्यं खलु। नाम कर्मणां विद्यार्थत्वं येन वाक्येन उच्यते तस्मिन् वाक्ये केन शब्देन कर्माणि विहितानि इति द्रष्टव्यम्। तत्र कर्माणि केन शब्देन विहितानि? यज्ञादिशब्देन विहितानि। यज्ञशब्दः नित्यकर्मसु यथा वर्तते काम्यकर्मसु अपि तथैव वर्तते। एवञ्च यज्ञशब्दाविशेषात् सर्वेषां नित्यानां काम्यानां च कर्मणां विनियोगः विद्यार्थत्वं सर्वेषां कर्मणाम् अस्ति। एवञ्च संक्षेपशारीरके किमुच्यते? नित्यानामेव कर्मणां विद्यार्थत्वम् इति नास्ति, नित्यानामिव काम्यानामपि कर्मणां विद्यार्थत्वम् अस्त्येव। कुतः? यज्ञेन दानेन तपसा नाशकेन इति यज्ञशब्दाविशेषात्। हम्म। इदानीं पुनः आशङ्का आगच्छति। ह्यः अस्माभिः चिन्तितः अयं विषयः। इदानीं प्रकृतिवद् विकृतिः कर्तव्या इति अतिदेशेन प्रकृतौ विद्यमानमङ्गजातं विकृतौ आगच्छति। किन्तु तत्र प्रकृतौ यत् क्लुप्तः उपकारः, प्रकृतौ अङ्गजातस्य यः क्लुप्तः उपकारः वर्तते तादृश उपकारातिरेकेण उपकारान्तरं अत्र न कल्प्यते, विकृतौ न कल्प्यते। एवञ्च प्रयाजादीनां यः उपकारः प्रकृतौ प्रसिद्धः स एव उपकारः अतिदिष्टानां प्रयाजादीनाम् अत्र विकृतौ कल्प्यते इति तत्र तत्र सिद्धं। पूर्वमीमांसायाम् अयं विचारः उक्तः। तद्वदेव प्रकृतेऽपि किं वक्तव्यं? यावज्जीवम् अग्निहोत्रं जुहुयात् इत्यादिना नाम यावज्जीव विधानोक्तरीत्या नाम नित्यत्वेन यत् फलं तेषां वर्तते, नित्यविधित्वेन येषां फलं यादृशं फलं तेषां वर्तते नित्यानां, तादृशमेव फलं विद्यार्थत्वेपि वक्तव्यम्। नाम इदानीं,
नित्यानां नैमित्तिकानां च कर्मणां किं फलम् इत्युक्तौ दुरितक्षयः फलम्। तत्र तदेव क्लुप्तम्। एवञ्च विद्यार्थत्वेन क्रियमाणानामपि तेषां दुरितक्षयः फलम् इति वक्तुं शक्यते। किन्तु काम्यानां कर्मणां यत् फलं प्रसिद्धं स्वर्गादिकं तत् प्रकृतौ विद्यार्थत्वपक्षे नोपयुज्यते, उपयोगः नास्ति। अतः तन्न गृह्यते। नाम नित्यानामेव काम्यानाम् अत्र ग्रहणं न क्रियते। यद्यपि यज्ञशब्दः वर्तते, यद्यपि यज्ञशब्देन काम्यकर्मणामपि ग्रहणं स्यात्, किन्तु तेषां यत् फलं वर्तते स्वर्गादिकं तस्य प्रकृते अनुपयोगात्, विद्यार्थत्वपक्षे अनुपयोगात् स्वर्गसाधनीभूत काम्यकर्मणाम् अत्र ग्रहणं न क्रियते इति पूर्वम् उक्तं खलु। तत्र समाधानं वक्तव्यम्। प्रकृतौ क्लुप्तोपकारकाणां पदार्थानां क्लुप्तप्राकृतोपकार क्लुप्तप्राकृत उपकारातिदेशमुखेनैव विकृतेष्वतिदेशेन सम्बन्धः, न तु पदार्थानाम् अतिदेशानन्तरम् उपकारकल्पना इति। न तत्र प्राकृतोपकारातिरिक्त उपकारकल्पना प्रसक्तिः। इह तु तत्र एते वदन्ति संक्षेप शारीरकाचार्याः, प्रकृतिविकृतिभावस्थले, नाम प्रकृतिविकृतिभावस्थले अङ्गजातस्य उदाहरणं यदुक्तं तत् प्रकृते न सम्बध्यते। कुतः इत्युक्तौ तत्र व्यवस्था का अस्ति इति द्रष्टव्यं। तत्र किमस्ति, उपकारपृष्ठभावेन अङ्गजातस्य प्राप्तिः इति। नाम इदानीं अत्र नाम क्वचित् विकृतियागेषु पुरोडाशाद्यपेक्षा नास्ति, तदा अवहननादिप्राप्तिर्भवति वा? न भवति। यदि अवहननेन साध्यः उपकारः प्रकृते वर्तते, नाम विकृतौ विकृतयागे यदि अवहनन साध्यः उपकारः यदि वर्तते तदा एव अवहननस्य प्राप्तिर्भवति। यदि अवहननेन कर्तव्यं किमपि अत्र नास्ति तर्हि तस्य प्राप्तिरेव न भवति। एवञ्च उपकारपृष्ठभावेनैव प्राकृत प्राकृतानाम् अङ्गानां विकृतौ विनियोगः तत्र उक्तः। प्रकृते तु तथा नास्ति। नाम तत्र किमस्ति, उपकारः वर्तते चेत्, नाम विकृतौ प्राकृतानाम् अङ्गानां उपकारः अत्र अपेक्षते चेत् तेषाम् अत्र विनियोगः भवति, अतिदेशः भवति, नो चेन्न भवति। प्रकृते तु तथा नास्ति। नाम विद्यार्थत्वपक्षे प्रकृते किमस्ति, यज्ञशब्दाविशेषात् विद्यार्थत्वेन नित्यानां कर्मणामिव काम्यानामपि कर्मणां प्राप्तिर्वर्तते। एवञ्च प्राप्तानां तेषां सम्भूय कश्चन नूतनः उपकारः कल्पनीयः। अवगतं? तत्र उदाहरणे किमस्ति, प्रकृतिविकृतिभावस्थले विकृतौ उपकारः अपेक्षते वा न वा इति द्रष्टव्यं। यदि तत् साध्यः उपकारः वर्तते, अपेक्षते, तर्हि प्राकृतानाम् अङ्गानाम् अत्र अतिदेशः, अङ्गातिदेशानन्तरम् उपकारकल्पना इति नास्ति। उपकारपृष्ठभावेनैव अङ्गानाम् अतिदेशः। किन्तु प्रकृते विद्यार्थत्वपक्षे तथा नास्ति। यज्ञेन दानेन तपसा नाशकेन इति साधारणश्रुत्या अविशेषश्रुत्या सर्वेषां कर्मणां विद्यार्थत्वेन प्राप्तिर्वर्तते। प्राप्तानां तेषाम् अतिरिक्तः उपकारः कल्पनीयः, नाम स्वर्गाद्यतिरिक्तः कश्चन उपकारः कल्पनीयः इति अस्ति विशेषः। अवगतो वा अयं विषयः, अयं विचारः अवगतो वा? अवगतश्चेत् अग्रे गच्छामि। आचार्य दृष्टान्तदार्ष्टान्तिकयोः तत्र साम्यं वा वैषम्यं वा नावगतम्। वैषम्यं नावगतम्। तत्र प्रकृतिविकृतिभावस्थले किमस्ति, इदानीं प्रयाजादिकं स्वीकरोतु। प्रयाजादिकं प्रकृतियागे वर्तते। एवं प्रकृतिवद्विकृतिः कर्तव्या इत्यतिदेशेन प्रयाजादीनामपि प्राप्तिर्भवति। कुतः इत्युक्तौ प्रयाजसाध्यः अपूर्वविशेषः विकृतावपि अपेक्षते। एवञ्च प्रकृतियागे यथा
प्रयाजसाध्यः प्रयाजसाध्यम् अपूर्वम् अपेक्षते विकृतियागेऽपि प्रयाजसाध्यस्य अपूर्वस्य अपेक्षा वर्तते अतः तादृश अपूर्वार्थत्वेन प्रकृतिवद् विकृतिः कर्तव्या इत्यतिदेशबलात् प्रयाजादीनां प्राप्तिर्वर्तते नाम उपकारं दृष्ट्वैव अङ्गजातस्य अत्र अतिदेशो भवति विकृतियागस्थले प्रथमतः उपकार प्रथमतः उपकारापेक्षा उपकारः वर्तते चेत् उपकारपृष्ठभावेनैव प्रकृतौ अङ्गजातस्य विकृतौ आगमनम् अतिदेशः भवति किन्तु अयं दृष्टान्तः अवगतः खलु कथं भवति इति आम् दृष्टान्तः अवगतः दृष्टान्तः अवगतः नाम उपकारपृष्ठभावेनैव अङ्गजातस्य प्राप्तिः भवति विकृतियागे दार्ष्टान्तिके किमस्ति इत्युक्तौ तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन इति वर्तते अत्र यज्ञेन दानेन वेदानुवचनेन इत्यादि सामान्य शब्दबलात् यज्ञेन इति वर्तते खलु वेदानुवचनम् इत्यादिकं भवतु नाम यज्ञेन इति वर्तते यज्ञशब्दः नित्यकर्मणि यथा प्रसिद्धः तथा काम्यकर्मण्यपि प्रसिद्धः यज्ञशब्दः एवञ्च यज्ञेन विविदिशन्ति इत्युक्तत्वात् नित्यानामिव काम्यानामपि कर्मणां विद्यार्थत्वम् अवगतम् नाम श्रुतिबलादेव साक्षात् श्रुतिबलादेव विद्यार्थत्वं केषाम् अवगतं सर्वेषां यज्ञानां नाम सर्वेषां कर्मणां विद्यार्थत्वम् अवगतम् अतः विद्यार्थत्वेन प्राप्तानाम् एतेषां कर्मणां कश्चन विद्योपयुक्तः उपकारः कल्पनीयः अवगतम् उपकारपृष्ठभावेन प्राप्तिर्नास्ति श्रुत्या साक्षात् प्राप्तानां कर्मणां विद्यानुकूलः कश्चन नूतनः उपकारः कल्पनीयो भवति अवगतम् इदानीं तत्र उपकारपृष्ठभावेन प्राप्तिः अत्र प्राप्तानाम् उपकारकल्पनम् इति विशेषः तत्र आदौ उपकारः ततः परं कल्पनम् अत्र आदौ कल्पनं ततः परम् उपकारकल्पनम् अत्र नाम दार्ष्टान्तिके उपकारः अनन्तरं कल्प्यते तत्र दृष्टान्ते उपकारः वर्तते वा न वा इति दृष्ट्वा अतिदेशो भवति भवतु इह तु प्रत्यक्षश्रुत्या प्रथममेव विनियुक्तानां यज्ञादीनाम् उपदिष्टानाम् अङ्गानामिव पश्चात्कल्पनीयः उपकारः प्रथमावगतविनियोगनिर्वाहाय अक्लुप्तोऽपि सामान्यशब्दोपात्त नित्यकाम्यसाधारणः कथं न कल्प्यः इदानीं विकृतियागे प्रत्यक्षश्रुत्या किञ्चित् अङ्गजातम् उपदिश्यते नाम यथा प्रकृतिः तथैव विकृतियागोऽपि क्रियते इति नास्ति खलु विकृतौ नूतनम् अङ्गजातं किञ्चित् उपदिश्यते विकृतियागप्रकरणे एवञ्च विकृतौ उपदिष्टस्य अङ्गजातस्य अनन्तरमेव उपकारः कल्प्यते अत्र उपकारपृष्ठभावेन इति नोच्यते एवमेव अत्रापि प्रत्यक्षश्रुत्या सर्वस्यापि यज्ञशब्देन सर्वेषामपि कर्मणां विद्यार्थत्वम् अवगतमिति कृत्वा उभयसाधारणः कश्चन कल्पनीयः एव भवति अक्लुप्तोऽपि कश्चन सामान्यशब्दोपात्त सकलनित्यकाम्यसाधारणः कथं न कल्प्यः उपकारः अध्वरमीमांसकैरपि उपकारमुखेनैव पदार्थान्वये एव क्लुप्तोपकारनियमः पदार्थान्वयानन्तरम् उपकारकल्पने तु अक्लुप्तोऽपि विनियुक्तपदार्थानुगुण्येन उपकारः कल्पनीयः इति सम्प्रतिपद्यैव बाधलक्षणारम्भसिद्ध्यर्थम् उपकारमुखेन विकृतिषु प्राकृतान्वयः दशमाद्ये समर्थितः तेषाम् अध्वरमीमांसकाः इत्युक्तौ पूर्वमीमांसकाः कर्ममीमांसकाः अध्वरम् इत्युक्तौ कर्म कर्ममीमांसकैः अध्वरमीमांसकैः किं निर्णीतम् इत्युक्तौ उपकारमुखेन पदार्थान्वयः यत्र भवति तत्रैव क्लुप्तोपकारनियमः अवगतं नाम उपकारं दृष्ट्वा यत्र अङ्गजातस्य अतिदेशः तत्रैव अपेक्षितस्यैव अङ्गजातस्य अतिदेशः इति नियमः
यत्र तु पदार्थान्वयानन्तरम् उपकारकल्पना तत्र अक्लुप्तोऽपि उपकारः कल्पनीय एव भवति। नाम प्रत्यक्षश्रुत्या इदमत्र अङ्गम् इति ज्ञायते। नाम अस्मिन् सौरयागे इदमङ्गम् इति अवगतम्। इदानीम् अवगतस्य नाम यागाङ्गत्वेन विहितस्य अस्य कश्चन उपकारः नूतनतया कल्पनीयो भवति। अवगतम्? अक्लुप्तोऽपि विनियुक्तपदार्थानुगुण्येन उपकारः कल्पनीयः इति सम्प्रतिपद्यैव बाधलक्ष बाधलक्षणारम्भसिद्ध्यर्थम् उपकारमुखेन विकृतिषु प्रकृतान्वयः दशमाद्ये समर्थितः। नाम तत्र तत्र तस्मिन् विचारे दशमे अध्याये आदौ अयं विचारः समर्थितः वर्तते। नाम मीमांसकानामपि सम्मतः अयमर्थः इति। किञ्च यदि नावगम्यते तर्हि पृच्छतु, अहं वदामि, चिन्ता नास्ति। अहम् अग्रे गच्छन् भवामि, नावगम्यते चेत् पृच्छतु। किञ्च क्लुप्तोपकारलाभात् नित्यानामेव अयं विनियोगः इत्यभ्युपगमे नित्येभ्योऽपि नित्येभ्यः दुरितक्षयस्य तस्माच्च ज्ञानोत्पत्तेः अन्यतस्सिद्धौ व्यर्थोऽयं विनियोगः। अन्यतस्तदसिद्धौ ज्ञानापेक्षित उपकारजनकत्वं तेषु अक्लुप्तम् इति अविशेषात् नित्यकाम्यसाधारणः विनियोगः दुर्वारः। किञ्च इयं युक्तिः अतीव प्रबला युक्तिः। किम् इत्युक्तौ अत्र पश्यतु, इदानीं नित्यानामेव कर्मणां विद्यार्थत्वं, काम्यानां कर्मणां विद्यार्थत्वं नास्ति इत्युक्तम्। तत्र हेतुः कः इत्युक्तौ, नित्यानां कर्मणां यत् फलं प्रसिद्धं दुरितक्षयः इति, तत् नाम दुरितक्षयं विद्या अपेक्षते। एवञ्च नित्यानां फलं दुरितक्षयं विद्या अपेक्षते, काम्यानां फलं स्वर्गादिकं विद्या नापेक्षते। अतः नित्यानामेव विनियोगः इत्युक्तं खलु। इदानीं यदि नित्यानां कर्मणां दुरितक्षयार्थम्, एकं निमेषम्, इदानीम् आगच्छामि, भवतु। इदानीं किं पृच्छन्ति, नित्यानां कर्मणां यत् फलं दुरितक्षयः इति, तं दुरितक्षयं विद्या अपेक्षते। अतः नित्यानामेव कर्मणां विद्यार्थत्वम् इति। भवतु अत्र इदं वक्तव्यं, दुरितक्षयस्य ज्ञानाङ्गत्वं दुरितक्षयजनकत्वञ्च नित्यकर्मणां यदि वाक्यान्तरेणैव सिद्धं तर्हि यज्ञेन दानेन तपसा नाशकेन इति वाक्यं व्यर्थम्। पुनः एकवारं वदामि। इदानीं तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा नाशकेन इति वाक्येन कर्मणां विद्यार्थत्वं बोध्यते, विद्याङ्गत्वं बोध्यते इति वक्तव्यं खलु। अनेनैव वाक्येन कर्मणां विद्याङ्गत्वं विधीयते इति वक्तव्यं। भवतु अत्र इदमुच्यते, विद्याङ्गत्वं नित्यानां कर्मणां कथम् उक्तं? दुरितनिबर्हणद्वारा, दुरितक्षयद्वारा नित्यानां कर्मणां विद्यार्थत्वम् इत्युक्तम्। इदानीं यदि अनेन वाक्येन सः विषयः अवगम्यते वा, वाक्यान्तरेण अवगम्यते वा इति प्रश्नः। नाम तमेतं वेदानुवचनेन इति वाक्येनैव नित्यानां कर्मणां दुरितक्षयद्वारा विद्यार्थत्वम् अवगम्यते इत्युच्यते वा, उत वाक्यान्तरेण इत्युच्यते वा? यदि अनेनैव वाक्येन, नाम तमेतं वेदानुवचनेन इति वाक्येनैव नित्यानां कर्मणां दुरितक्षयद्वारा विद्यार्थत्वम् अवगम्यते इति यदि उच्यते, तर्हि एतादृशवाक्यात् प्राक् नित्यानां कर्मणां दुरितक्षयद्वारा विद्यार्थत्वं न प्राप्तम् इत्येव खलु आगतम्। तर्हि यथा नित्यानां कर्मणां दुरितक्षयद्वारा विद्यार्थत्वं न प्राप्तं, काम्यानामपि कर्मणां तन्न प्राप्तं पूर्वम्।
अप्राप्तत्व साम्यात् यज्ञशब्देन उभयमपि कर्म जातं, नाम नित्यकर्मवत् काम्यकर्म अपि गृहीत्वा उभयोरपि कर्मणोः नाम उभयविधस्यापि कर्मणः दुरितक्षयद्वारा विद्यार्थत्वं कल्पितम् अनेनैव वाक्येन। भवतु द्वितीयः अन्यः पक्षः स्वीक्रियते, नाम एतादृशवाक्यात् प्रागेव नित्यकर्मणां दुरितक्षयद्वारा विद्यार्थत्वं सिद्धम्, एतादृशवाक्यात् प्रागेव सिद्धं, काम्यानां कर्मणां तन्न सिद्धम् इति विशेषः वर्तते अनयोः काम्य नित्यकर्मणोः इत्युक्तौ। तथा सति यज्ञेन दानेन इति वाक्यं व्यर्थं स्यात्, यतः एतादृशवाक्यं विनैव वाक्यान्तरेणैव नित्यानां कर्मणां दुरितक्षयद्वारा विद्यार्थत्वं सिद्धमेव, सिद्धस्यैव पुनः विधानं नास्ति खलु, अतः इदं वाक्यं यज्ञेन दानेन इति वाक्यं व्यर्थं स्यात्। अतः यदि नूतनतया कल्पनीयं तर्हि उभयसाधारणमेव कल्प्यताम्, साधारण्येनैव विद्यार्थत्वं कल्प्यताम् इति। अयं विषयः अवगतः खलु? एकवारं पठामि, नावगतश्चेत् पृच्छन्तु। किञ्च क्लुप्तोपकारलाभात् नित्यानामेव अयं विनियोगः इत्यभ्युपगमे नित्येभ्यः दुरितक्षयस्य तस्माच्च ज्ञानोत्पत्तेः अन्यतः सिद्धौ व्यर्थोऽयं विनियोगः। नाम नित्येभ्यः दुरितक्षयो भवति, दुरितक्षयाच्च ज्ञानोत्पत्तिर्भवति इति वाक्यान्तरेणैव यदि सिद्धं तर्हि तमेतं वेदानुवचनेन यज्ञेन दानेन इति वाक्यं व्यर्थं स्यात् इति विनियोगः व्यर्थः। अन्यतः तदसिद्धौ, नाम नित्येभ्यः दुरितक्षयः दुरितक्षयात् ज्ञानोत्पत्तिः इत्ययं विषयः वाक्यान्तरेण न प्राप्तः, अनेनैव वाक्येन ज्ञायते इति चेत् तर्हि तदसिद्धौ ज्ञानापेक्षित उपकारजनकत्वं नित्येषु अक्लुप्तम् इति अविशेषात् नित्यकाम्यसाधारणः विनियोगः दुर्वारः। यथा नित्येषु असिद्धं काम्येष्वपि तथा असिद्धं, किञ्च साम्यात् असिद्धत्वाविशेषात् नित्यकाम्योभयसाधारणमेव उभयसाधारण्येनैव उपकारः कल्प्यते इत्येव भवतु। अवगतः खलु विषयः? अग्रे गच्छामि। अवगतम्। भवतु। ननु नित्यानां दुरितक्षयमात्रहेतुत्वस्य अन्यतः सिद्धावपि विशिष्य ज्ञानोत्पत्तिप्रतिबन्धक दुरितनिबर्हकत्वं न सिद्धम्, किन्तु अस्मिन् विनियोगे सति ज्ञानोद्देशेन नित्यानुष्ठानात् अवश्यं ज्ञानं भवति, इतरथा शुद्धिमात्रं न नियता ज्ञानोत्पत्तिः इति सार्थकोऽयं विनियोगः इति चेत् भवतु। अत्र पूर्वपक्षी पुनः एवं वदति, तत्र यज्ञेन दानेन इति इदं विद्वद्वाक्यम् इत्युच्यते। तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति इति वर्तते खलु, विविदिशन्ति इति उक्तत्वात् विद्वद्वाक्यं अथवा विविदिषावाक्यम् इति भवतु। इदं विविदिषावाक्यम् इत्युच्यते। विविदिषावाक्येन विद्यार्थत्वं कर्मणाम् उच्यते। भवतु एतादृश वाक्यं विना वाक्यान्तरे, नाम यावज्जीवमग्निहोत्रं जुहुयात् इत्यादि वाक्येन किम् अवगम्यते इत्युक्तौ नित्यानां कर्मणां दुरितक्षयमात्रहेतुत्वं ज्ञायते वाक्यान्तरेण। तत् सिद्धावपि विशिष्य ज्ञानोत्पत्तिप्रतिबन्धकः यः दुरितविशेषः तन्निबर्हकत्वं तन्निवर्तकत्वं तु अनेनैव विविदिषावाक्येन ज्ञायते। अस्मिन् विनियोगे सति ज्ञानोद्देशेन नित्यानुष्ठानात्, नित्यानां कर्मणां ज्ञानोद्देशेन अनुष्ठानात् अवश्यं ज्ञानं भवति, इतरथा शुद्धिमात्रं भवति, ज्ञानोत्पत्तिः नियमेन भवति इति नास्ति इति यदि पूर्वपक्षी वदति तर्हि तत्र एवं समाधानं वक्तव्यं। तर्हि नित्यानामपि अक्लुप्तमेव ज्ञानोत्पत्तिप्रतिबन्धक दुरितनिबर्हणं ज्ञानसाधन विशिष्ट गुरुलाभ श्रवणमनन श्रवणादि संपादक अपूर्वं च द्वारं कल्पनीयम् इति
अक्लुप्तोपकारकल्पना विशेषात् न सामान्यश्रुत्युपपादितः नित्यकाम्यसाधारणः विनियोगः भञ्जनीयः। नाम अनेन पूर्वपक्षिणा किमुक्तं? नित्यानां कर्मणां दुरितक्षयहेतुत्वमात्रं सिद्धं वाक्यान्तरेण। विदिशा वाक्येन तु ज्ञानोत्पत्तिप्रतिबन्धकदुरितनिर्बर्हकत्वं विशिष्य उच्यते, विशिष्य ज्ञाप्यते। तर्हि अयम् अंशः सिद्धः खलु। ज्ञानोत्पत्तिप्रतिबन्धक दुरितनिबर्हकत्वं नित्यकर्मसु अप्राप्तं खलु वाक्यात् प्राक्। एवञ्च अप्राप्तत्वात् सामान्यश्रुत्यनुसारेण नित्यकाम नित्यकाम्योभयसाधारण्येनैव ज्ञानोत्पत्तिप्रतिबन्धकदुरितनिबर्हकत्वं कल्प्यताम्। अतः सामान्यश्रुत्युपपादितः नित्यकाम्यसाधारणः विनियोगः न भञ्जनीयः अत्र इति संक्षेपशारीरकाणां पक्षः। एवञ्च एतेषां पक्षे किमस्ति? काम्यं कर्म वा भवतु नित्यं कर्म वा भवतु यत्किञ्चित् कर्म ज्ञानं मनसि निधाय, नाम ज्ञानं मे मम फलं मास्तु ज्ञानं मे भवतु इति विचिन्त्य यदि करोति तर्हि तत् स्वर्गार्थं न भवति। ज्योतिष्टोमोऽपि यागः स्वर्गार्थो न भवति, ज्ञानमुद्दिश्य करोति इति कृत्वा ज्ञानमे चित्तशुद्धिद्वारा ज्ञानमेव तस्य फलं भवति। नित्यानामेव काम्यानामपि कर्मणां विद्यार्थत्वम् अस्ति इति अयं पक्षः भवतु। इदानीं विचारान्तरं ननु एवमपि कथं तत्र द्वारकल्पना इति अस्ति तत् अत्र इदं ज्ञानोत्पत्तिप्रतिबन्धकदुरितनिबर्हणं नाम ज्ञानोत्पत्तिप्रतिबन्धक दुरितक्षयार्थत्वं कल्प्यते। नाम केवलं तावन्मात्रं नास्ति, इदानीं मध्ये अपूर्वस्यापि प्रवेशः कल्पनीयः। अन्यथा किं भवति? अपूर्वप्रवेशाभावे साधनान्तरेणापि इदं स्यादिति भवेत्। अतः ज्ञानसाधन विशिष्टगुरुलाभ श्रवणमननादि संपादक अपूर्वम् इदं पूर्वम् अस्माभिः चिन्तितं खलु। कर्मणां विविधिषार्थत्वपक्षापेक्षया विद्यार्थत्वपक्षे कः भेदः वर्तते, वैलक्षण्यं किमस्ति इति चेत् ज्ञानार्थत्वपक्षे कर्माणि अपूर्वं जनयित्वा विद्याम् अवश्यम् उत्पादयन्ति विशिष्टगुरुलाभादि सम्पादनद्वारा इति उक्तं खलु। एवञ्च तदत्र पुनः स्मारयन्ति किमिति? नित्यानि कर्म नित्यानां कर्मणामिव काम्यानामपि कर्मणाम् एतादृशं द्वारं मध्ये कल्पनीयं। किमिति? ज्ञानसाधनीभूत विशिष्टगुरुलाभ श्रवणमननादि संपादक अपूर्वं फलं कल्पनीयम्। इदं पूर्वं न सिद्धम्। दुरितक्षयनिबर्हकत्वं यद्यपि सिद्धं स्यात्, नित्यानां कर्मणां दुरितक्षयहेतुत्वं यद्यपि सिद्धं स्यात् वाक्यान्तरेण, किन्तु ज्ञानसाधन विशिष्टगुरुलाभ श्रवणमननादि संपादक अपूर्वजनकत्वं नित्यानां कर्मणां न सिद्धं खलु, वाक्यान्तरेण न सिद्धम्। अनेनैव वाक्येन वक्तव्यम्। एवञ्च नित्यानामिव काम्यानामपि कर्मणां तत् कल्प्यताम्। नूतनः एव उपकारः खलु कल्प्यते अत्र। अतः उभयसाधारणः एव उपकारः भवतु इति। अवगतो वा अयं विषयः? अवगतम्। न पूर्वोक्तस्यैव एकवारं स्मारयति, पूर्वोक्तमेव स्मारयन्ति। विनियोगः भञ्जनीयः ननु भवतु। इदानीं अयमपि कश्चन संक्लिष्टः विषयः। अयमपि किञ्चित् ईषदिव भवति। एतावत्पर्यन्तं कर्मणां परम्परया विनियोगः उक्तः, किन्तु इतोपि तत्र संशयः अवशिष्टः, तं विचारयन्ति। ननु एवमपि कथं कर्मणैव हि संसिद्धिमास्थिता जनकादयः इत्यादि स्मरणनिर्वाहः न च तस्य विद्यार्थकर्मानुष्ठानपरत्वम्। विविदिषा वाक्ये ब्राह्मणग्रहणेन ब्राह्मणानामेव विद्यार्थकर्मण्यधिकारप्रतीतेः। अतः जनकाद्यनुष्ठितकर्मणां साक्षादेव मुक्त्युपयोगः वक्तव्यः। अत्र पूर्वपक्षी पृच्छति
कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः इति वर्तते। कुत्र भगवद्गीतायाम् अस्ति। जनकादयः ये राजानः ते कर्मणैव हि संसिद्धिम् आस्थिताः। तत्र संसिद्धिशब्देन अन्यः एव अर्थः अभिप्रेतः। प्रकृते मोक्षरूपा संसिद्धिः। एवञ्च मोक्षरूपया मोक्षरूपं संसिद्धिं प्राप्ताः जनकादयः केन? कर्मणैव न विद्यया। एवकारेण विद्याव्यवच्छेदः इत्यवगम्यते। तथा तथा पूर्वपक्षी बुद्धौ संस्थाप्य पृच्छति कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः इति वाक्यस्य का गतिः? तत्र कर्मणां परम्परया विद्यासम्पादनद्वारा मोक्षजनकत्वम् उक्तं खलु, मोक्षहेतुत्वम् उक्तं खलु विद्यासम्पादनद्वारा इत्युक्तौ तथा प्रकृते न सम्भवति। यतः कर्मणां विद्यासम्पादनद्वारा मोक्षहेतुत्वं केन वाक्येन उच्यते? विविदिषावाक्येन उच्यते। विविदिषावाक्ये किमस्ति? तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा नाशकेन इति। एवञ्च ब्राह्मणपदग्रहणात् ब्राह्मणानामेव विद्याङ्गकर्मसु अधिकारः इत्यवगम्यते। यथा राजा राजसूयेन स्वराज्यकामो यजेत इति वर्तते। नाम स्वराज्यकामः यः राजा, नाम राजा सन् स्वराज्यकामं यदि स्वराज्यं कामयते तदा राजसूयेन यजेत इति विधि। तत्र अन्येषाम् अधिकारो नास्ति। तद्वत् प्रकृतेपि ब्राह्मणानामेव विद्याङ्गकर्मसु अधिकारः इति अवगम्यते। नाम पूर्वपक्षी पृच्छति भ्रमेण तत्र दृष्ट्वा ब्राह्मणपदग्रहणेन तेषामेव अधिकारः इति अवगम्यते। एवञ्च अत्र एवं कल्प्यत ब्राह्मणैः प्रथमम् अवश्यं कर्म अनुष्ठेयं, कर्मद्वारा विद्यां सम्पादयन्ति, विद्यया च मोक्षं प्राप्नुवन्ति इति तेषां पद्धतिः भवतु। अन्येषां तु तथा नास्ति। यतः तेषां विद्यार्थकर्मसु अधिकारो नास्ति, अतः तेषां साक्षात् कर्मभिरेव मोक्षः लभ्यते। तदेव भगवद्गीतायाम् उच्यते कर्मणैव हि संसिद्धिं, कर्मणैव संसिद्धिं प्राप्ताः तेषां विद्यापेक्षा नास्ति, यतः विद्यार्थकर्मसु अधिकाराभावात् इत्यादिकं योजयित्वा पूर्वपक्षी पृच्छति। अवगतः खलु पूर्वपक्षिणाम् अभिप्रायः? अग्रे गच्छामि। अतः जनकाद्यनुष्ठितकर्मणां साक्षादेव मुक्त्युपयोगः वक्तव्यः इति चेत् मैवं तथा नास्ति। विविदिषावाक्ये ब्राह्मणग्रहणस्य त्रैवर्णिकोपलक्षणत्वात् यथाहुः अत्र भवन्तः वार्तिकाराः भवतु। अस्ति खलु नाम एतेषां वैदिककर्मणाम् इतोपि अग्रे विचारः आगच्छति। नाम त्रैवर्णिकानां विद्याङ्गवैदिककर्मसु अधिकारः, अन्येषां शूद्राणामपि अस्त्येव विद्याङ्गकर्मसु अधिकारः, किन्तु तदाश्रमप्रसिद्धकर्मसु तदाश्रमप्रसिद्धकर्मणामेव तत्र विद्यार्थत्वम्। एवञ्च वैदिककर्मसु त्रैवर्णिकानाम् अधिकारः वर्तते इति कृत्वा अत्र ब्राह्मणग्रहणं त्रैवर्णिकानाम् उपलक्षणम्। एवञ्च विद्याङ्गकर्मसु अस्त्येव त्रैवर्णिकानाम् अधिकारः। तदेव अत्र भवन्तः वार्तिकाराः यथाहुः ब्राह्मणग्रहणं चात्र द्विजानाम् उपलक्षणं, द्विजानां नाम त्रैवर्णिकानाम् उपलक्षणं, नाम येषाम् उपनयनं वर्तते, उपनयनानन्तरं द्वितीयं जन्म इत्युच्यते। अतः द्विजातयः इत्युक्तौ त्रैवर्णिकाः। एवञ्च द्विजानाम् उपलक्षणम् अविशिष्टाधिकारत्वात् सर्वेषाम् आत्मबोधने सर्वेषाम् अधिकारः वर्तते इति कृत्वा ब्राह्मणानामेव ग्रहणम् इति नियमो नास्ति। एवञ्च अत्र ब्राह्मणशब्देन त्रैवर्णिकाः ग्राह्याः, न केवलं ब्राह्मणाः। न हि विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति विपरिणमिते विद्याकामाधिकारविधौ ब्राह्मणपदस्य अधिकारिविशेषसमर्पकत्वं युज्यते।
भवतु अत्र कश्चन मीमांसकन्यायः द्रष्टव्यः। तत्र मीमांसकानां शाब्दबोधद्वयं भवति। नाम शाब्दबोधद्वयं नाम मीमांसकानां शाब्दबोधद्वयं भवति इति नियमः न क्रियते। नाम शाब्दबोधद्वयम् अपेक्षितम् इति मीमांसकाः वदन्ति। तत्र भावनामुख्यविशेषकशाब्दबोधः इति प्रसिद्धं खलु। नैयायिकानां प्रथमान्तार्थमुख्यविशेषकशाब्दबोधः, वैयाकरणानां धात्वर्थमुख्यविशेषकशाब्दबोधः, तद्वत् मीमांसकानां भावनामुख्यविशेषकः शाब्दबोधः प्रथमतः भवति। भावनायां भाव्यं किं, करणं किम्, इति कर्तव्यता का इति रीत्या प्रथमतः एकः बोधः भवति। बोधानन्तरं तत्र पार्ष्ठिकबोधः इति अन्यः बोधः भवति। पार्ष्ठिकबोधात् प्राक् नाम प्राथमिकबोधोत्तरं पार्ष्ठिकबोधात् प्राक् नाम एकं वाक्यं मध्ये कल्पयन्ति। यथाश्रुतवाक्यात् नूतनं वाक्यं किञ्चित् कल्पयन्ति, किञ्चित् तस्य परिणामः भवति वाक्यस्य। तदेव पश्यतु अत्र किमस्ति, यथाश्रुतं वाक्यं किमस्ति, तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा नाशकेन इति प्राथमिकं वाक्यं, यथाश्रुतं वाक्यं। वाक्यात् शाब्दबोधः जातः, भावनामुख्यविशेषकशाब्दबोधो जातः। तदनन्तरं किञ्चित् विपरिणामं कृत्वा पार्ष्ठिकबोधात् प्राक् एकं वाक्यं कल्पयन्ति। तद्वाक्यं कथं भवति, विद्याकामः यज्ञादीन् अनुतिष्ठेत्। यतः विधिः न श्रूयते खलु, विधिरपेक्षते। नाम प्राप्ताप्राप्तविवेकन्यायेन किं प्राप्तं किमप्राप्तम् इति आलोच्य विचिन्त्य मीमांसां कृत्वा एकं वाक्यं तदनुकूलत्वेन रचयन्ति, कल्पयन्ति। अतः कल्पितश्रुतिः इति अस्य नाम। कथं कल्पयन्ति, विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति। अत्र इति विपरिणमिते विद्याकामाधिकारविधौ ब्राह्मणपदस्य अधिकारिविशेषसमर्पकत्वं युज्यते उद्देश्यविशेषणायोगात्। तत्र ग्रहैकत्वाधिकरणं ज्ञायते खलु। ग्रहं सम्मार्ष्टि इत्यत्र एकमेव ग्रहं सम्मार्ष्टि, यतः तत्र विभक्तिप्रत्ययः एकवचने प्रयुक्तत्वात् एकत्वमपि तत्र ज्ञायते इत्युक्तौ तथा नास्ति। ग्रहं सम्मार्ष्टि इत्यत्र उद्देश्ये विशेषणं न भवति, न सम्भवति इति कृत्वा उद्देश्यविशेषणम् अविवक्षितम् इति वदन्ति खलु। ग्रहैकत्वम् अविवक्षितं, सः विचारः ज्ञायते वा? ग्रहं सम्मार्ष्टि इत्यत्र ग्रहैकत्वम् न महोदय, अविवक्षितम् अवगम्यते वा? न जानामि महोदय। तत्र किमपि नास्ति। क्वचित् नाम ग्रहः इत्युक्तौ सोमलतायाः मर्शनानन्तरं सोमलतायाः रसः आगच्छति खलु। रसस्य एकत्र पात्रविशेषे, दारुपात्रविशेषे नाम नाम पात्रविशेषः भवति। पात्रविशेषे सोमलतायाः नाम सोमरसस्य स्थापनं भवति। तस्य पात्रविशेषस्य, दारुमयस्य पात्रविशेषस्य नाम किमुच्यते, ग्रहः इति। गृह्णाति इति ग्रहः। एवञ्च तत्र ग्रहं सम्मार्ष्टि इति, सम्मार्जनं नाम क्लीन्, शुद्धीकरणं। ग्रहं सम्मार्ष्टि इति विधिः वर्तते। अत्र ग्रहम् इति एकवचनश्रवणात् एकमेव ग्रहणं सम्मार्ष्टि इति प्राप्तं। तत्र विचार्य वदन्ति, तत्र ग्रहम् इत्युक्तौ उद्देश्यं, सम्मार्ष्टि इति विधेयम्। अत्र उद्देश्ये विशेषणं न न युक्तं। तत्र इतोपि महान् विचारः वर्तते, सः विचारः इदानीं मास्तु। तत्र उद्देश्यतावच्छेदकं द्वयं भाति। एकं ग्रहत्वं, द्वितीयं तु एकत्वं। तत्र ग्रहत्वमेव मुख्यं। ग्रहत्वस्यैव उद्देश्यतावच्छेदकम् अपेक्षितम्, एकत्वं तत्र न विवक्षितम्। नाम उद्देश्यतावच्छेदकम् एकमेव भवेत्। एवञ्च
ग्रहं सम्मार्ष्टि इत्यत्र एकत्वं न विवक्षितम्। अतः तत्र विद्यमानानां सर्वेषां ग्रहाणां पात्रविशेषाणां सम्मार्जनं विधीयते इति सिद्धान्तः कृतः। एवञ्च तेषाम् अयं न्यायः तत्र व्युत्पादितः उद्देश्ये विशेषणं न सम्भवति। उद्देश्यस्य उद्देश्यवाचकपदस्य पुनः विशेषणवाचकं पदान्तरं न भवति इति निर्णयः तत्र कृतः। तदेव आदाय अत्र उच्यते, भवतु अत्र विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति वर्तते खलु। इदानीं तत्र ब्राह्मणपदस्यापि योजना कर्तव्या। कथं कर्तव्यं? ब्राह्मणः सन् विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति वक्तव्यम्। किन्तु ब्राह्मणः सन् विद्याकामः इति उद्देश्यकोटौ ब्राह्मणपदस्यापि प्रवेशः कर्तुं न शक्यते उद्देश्यस्य विशेषण अयोगात्। अतः किं कर्तव्यं? विद्याकामम् अनूद्य यज्ञादीन् अनुतिष्ठेत् इति यज्ञादिविधानम् एवं ब्राह्मणत्वरूप अधिकारी विशेषण समर्पकत्वञ्च, नाम अधिकारी एवं भवेत्, अधिकारी ब्राह्मणो भवेत्, एवं सः अधिकारी विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति ब्राह्मणपदस्य अधिकारविशेषसमर्पकत्वमेव वक्तव्यम् इति तत्र उक्तम्। उद्देश्ये विशेषणायोगात् इत्यनेन इति न्यायेन भवतु तत्र नापि राजा स्वाराज्यकामः राजसूयेन यजेत इति स्वाराज्यकाम अधिकारे राजसूयविधौ स्वाराज्यकामः राजकर्तृकेण राजसूयेन यजेत इति कर्तृतया यागविशेषणत्वेन विधेयस्य राज्ञः राजकर्तृकराजसूयस्य अराज्ञा सम्पादयितुम् अशक्यत्वात्, अर्थात् इह यज्ञकर्तृकतया विधेयस्य ब्राह्मणस्य अर्थात् अधिकोटिनिवेशः युज्यते। आचार्य, तत्र ब्राह्मणपदस्य विशेषणत्वं न स्वीक्रियते तर्हि विद्याकामः एव अधिकारी भवति विविधिशास्त्रकर्मसु। तदेव किञ्चित् मया इतस्ततः वाक्यं कृतं, किमपि नास्ति। पूर्वपक्षी किं पृच्छति? वस्तुतः एवमेव पृच्छति, किमिति? ब्राह्मणः सन् विद्याकामः यज्ञादीन् अनुतिष्ठेत् इति उक्त्वा अत्र नियमं करोतु, अधिकारिविशेषणसमर्पकत्वं भवतु इति पूर्वपक्षी पृच्छति। तत्र सिद्धान्ती वदति ब्राह्मणः सन् विद्याकामः इति उद्देश्ये विशेषणतया ब्राह्मणपदस्य निवेशः कर्तुं न शक्यते, उद्देश्ये विशेष अयोगात् विद्याकामः इत्येव कर्तव्यं। तत्र ब्राह्मणः सन् विद्याकामः इति वक्तुं न शक्यते इति तत्र सिद्धान्तिना समाधानम् उक्तम्। अवगतं वा इदानीं? तर्हि विद्याकामस्य अधिकारित्वे शूद्राणामपि अधिकारित्वं स्यात् इति अस्ति अस्ति तदेव अग्रे निरूपयिष्यन्ति। शूद्राणामपि अस्त्येव विद्याङ्गकर्मसु, किन्तु वैदिकेषु कर्मसु अधिकारः वक्तुं न शक्यते। कुतः इत्युक्तौ तत्रैव पूर्वमीमांसायामेव कश्चन निर्णयः कृतः। किमिति? तत्र इदं न वैदिककर्मसु वैदिककर्म कर्तव्यं चेत् द्वयं किञ्चित् धर्मद्वयं किञ्चित् अपेक्षितं। किं तत्? आधानसिद्ध अग्निमत्ता, आधानेन अग्निः भवेत् प्रथमतः। इदानीं त्रैवर्णिकानां तत्र आधानं विहितं, शूद्राणाम् आधानं न विहितम्। एवञ्च आधानसिद्ध अग्निः शूद्राणां नास्ति इति कृत्वा वैदिकेषु कर्मसु अधिकारः न भवति। किञ्च अध्ययनविधिसिद्धा विद्या अपि अपेक्षते। एवञ्च उपनयनं कृत्वा उपनीतस्य विद्यायाम् अधिकारो नाम अध्ययने अधिकारो भवति इति कृत्वा उपनयनपूर्वकं यः वेदाध्ययनं करोति तस्यैव कर्मसु अधिकारः भवति। अवगतम्? एवञ्च उपनयनरहितस्य तस्य वैदिकेषु कर्मसु अधिकारः वक्तुं न शक्यते इति वैदिककर्मसु अधिकारः नास्ति इति
तत्र पूर्वतन्त्रे नाम पूर्वमीमांसायां कर्ममीमांसायां निर्धारितं प्रकृते किमुच्यते विद्याकामस्य शूद्रस्य स्ववर्णाश्रमधर्माः ये सन्ति जपादयः तेषामपि श्रीपञ्चाक्षरी जपादयः सन्ति वर्णाश्रमतया आचमनादिकं वर्तते शौचादिकं वर्तते इति अग्रे निरूपयिष्यन्ति अत्रैव एवञ्च तदीय तदीय वर्णाश्रम कर्मणां विद्यार्थत्वम् अस्ति एव तत्र वैदिकत्वविचारः नास्ति एव इति विद्याकामस्य शूद्रस्यापि विद्यार्थकर्मसु अधिकारः वर्तते किन्तु वैदिकेषु नास्ति तदीय वर्णाश्रमकर्मस्वेव इति तत्र व्यवस्था कृता नाम तैः शूद्रैः इदं सर्वं कर्तव्यमित्यपेक्षा नास्ति नाम वस्तुतः तत्र किं चिन्तयन्ति अधिकारो नास्ति इति श्रवणेन दूषयन्ति इतिवत् भवति किन्तु वस्तुतः त्रैवर्णिकानां गत्यन्तरं नास्ति इदं सर्वम् अत्यायाससाध्यम् इदं सर्वं कर्तव्यमेव भवति अग्निहोत्रादिकं सन्ध्यावन्दनादिकं वैश्वदेवादिकं सर्वम् अवश्यं कर्तव्यं भवति अन्येषां तु शूद्रादीनां इदं सर्वं न कर्तव्यम् अपेक्षा नास्ति स्वकीय वर्णाश्रमधर्मान् अनुष्ठाय चित्तशुद्धिं सम्पाद्य ज्ञानं सम्पादयितुं प्रभवन्ति इत्येव अन्ततो गत्वा उक्तं भवति भवतु अस्मिन् विषये इतोपि महान् विचारः आगच्छति तत्रैव पश्यामः महान् विचारः आगच्छति इतोपि श्रूयते खलु? पृच्छतु विद्यार्थकर्मसु शूद्राणाम् अधिकारः नास्ति परन्तु अपशूद्राधिकरणे स्मार्तकर्मसु शूद्राणाम् अधिकारः वर्णितः तद्वत् तर्हि तदेव पूजादिषु शूद्राणाम् अधिकारः अस्ति इति सिद्धान्त्यते वा? पूजादिषु तथा नास्ति इदानीम् अपशूद्राधिकरणे किमुक्तम् अपशूद्राधिकरणे तत्र भाष्ये तत्र कः प्रसङ्गः आगतः इत्युक्तौ उपासनायाम् अधिकारो वर्तते वा इति तत्र यदि स्मृतो अस्ति अथवा पाठानन्तरम् एकवारं पठतु तत्र रैक्वविषये विचारः रैक्वकथा आनीतः रैक्वः शूद्रः एवञ्च शूद्रस्य रैक्वो वा जानश्रुतिः रैक्वो नास्ति जानश्रुतिः शूद्रः सः रैक्वसमीपं गतवान् सः रैक्वः जानश्रुतिं हे शूद्र इति सम्बोधयति एवञ्च जानश्रुतिः शूद्रः इति अवगतः शूद्रस्य तस्य उपासनायाम् अधिकारः दृश्यते एवञ्च कर्मसु अधिकारो मास्तु शूद्राणाम् उपासनायां शूद्राणामपि अधिकारो भवतु इति तत्र विचारः आनीतः आनीय तत्र किमुक्तम् इत्युक्तौ वैदिकत्वाविशेषात् नाम यथा कर्म वैदिकं तथा उपासनमपि वैदिकमेव वैदिकत्वाविशेषात् शूद्राणां नास्ति अधिकारः किन्तु नाम पूजा सामान्य अधिकारो नास्ति इति नोक्तं वैदिकं कर्म यद् वर्तते तत्रैव अधिकारो नास्ति इति एवञ्च स्मृतिप्रसिद्धं यद् वर्तते तत्र सर्वत्रापि शूद्रस्य अधिकारः वर्तते एव तत्र बलात् वारयितुं न शक्यते एवञ्च विद्याधिकारोऽपि तेषां वारयितुं न शक्यते इति अपशूद्राधिकरणे निरूपितं नाम वैदिकं कर्म मास्तु स्मार्तं यद्यत् प्रसिद्धं तद्भवतु नाम वेदान्तश्रवणमपि वेदपूर्वकं मास्तु पुराणपूर्वकमस्तु इति तत्र आचार्यैः निरूपितं प्रकृतेपि स एव विचारः इतोपि ईषत् विवरणपुरस्सरं कथ्यते स एव विचारः अत्रापि आनीयते ततः भेदः कोऽपि नास्ति प्रश्नः समाहितो वा अथवा प्रश्नः धन्यवादः। तर्हि आचार्य केषां कर्मणां विद्यार्थत्वम् इति प्रश्ने सति वैदिकानाम् अवैदिकानां च वर्णाश्रमधर्माणां विद्यार्थत्वम् इति वक्तुं शक्यते। अस्ति सर्वेषामपि कर्मणां विद्यार्थत्वम् अस्ति इत्येव अन्ततो गत्वा स्थापयन्ति किन्तु तत्रापि इतोपि विचारः क्रियते नाम सर्वेषां नाम वैदिकानां कर्मणाम् इव अवैदिकानामपि कर्मणां विद्यार्थत्वसाम्यं वर्तते वा तत्र प्राबल्य दौर्बल्यादिकं नाम
उत्कृष्टत्वनिकृष्टत्वादिकं किञ्चित् वर्तते निकृष्टत्वादिकम् इत्युक्तौ वैदिकैः कर्मभिः झटिति चित्तशुद्धिर्भवति इतरैः कर्मभिः तथा झटिति न भवति इत्यादिकम् अपि विचार्यते अग्रे किन्तु तत्र सारः कः वर्तते इति किञ्चित् आलोच्य यदि पश्यामः तर्हि एवं ज्ञायते यदि अयं ब्राह्मणः तर्हि तदीयधर्माः सर्वेपि आचरणीयाः तदीयधर्माः एव विद्यार्थकर्माणि यदि शूद्रः तर्हि तदीयकर्मत्वेन यद्यत् प्रसिद्धं तत्सर्वमपि विद्यार्थं भवितुम् अर्हति तदेव विद्यार्थं तस्य एवञ्च स्वकीय वर्णाश्रमधर्माणां नाम तत्तत्पुरुषीय वर्णाश्रमकर्मणां विद्यार्थत्वम् इत्येव सिद्धान्तः इत्येव युक्ततमः इति अवगम्यते अवगतं खलु प्रश्नः अवगतः आम् आचार्य अवगतम् भवतु अग्रे गच्छामः भवतु अत्र विपरिणते वाक्ये ब्राह्मणः सन् विद्याकामः इति स्थाप्यताम् इत्युक्तौ उद्देश्ये विशेषणायोगान् न सम्भवति इत्युक्तम् भवतु तर्हि राजा राजसूयेन स्वाराज्यकामो यजेत इति वाक्यं वर्तते खलु तत्र किं कृतम् इत्युक्तौ राजा सन् स्वाराज्यकामः इति नोक्तम् उद्देश्य विशेषणायोगात् तर्हि किमुक्तम् इत्युक्तौ स्वाराज्यकामः राजकर्तृकेण राजसूयेन यजेत इति तत्र वाक्यं कृतं विपरिणतं वाक्यं तत् नाम राजकर्तृकः यः राजसूयः तेन यागेन स्वराज्यकामः यजेत इत्युक्तम् अनेन किं भवति अर्थात् किं भवति राजसूययागः राजकर्तृक एव राज्ञः एव तत्र अधिकारः इति अन्ततो गत्वा पर्यवस्यति तद्वत् प्रकृतेऽपि तदेव अस्ति अत्र पश्यतु राजकर्तृकराजसूयस्य अराज्ञा सम्पादयितुम् अशक्यत्वात् अर्थात् अधिकारकोटिनिवेशवत् एकं निमेषम् तद्वत् प्रकृतेऽपि किं कर्तव्यम् इह यज्ञादिकर्तृतया विधेयस्य ब्राह्मणस्य अर्थादधिकारकोटिनिवेशः युज्यते इति नाम किमस्ति इदानीं विद्याकामः ब्राह्मणकर्तृकयज्ञादीन् अनुतिष्ठेत् इति वक्तव्यं विपरिणतवाक्ये किमिति विद्याकामः ब्राह्मणकर्तृकयज्ञादीन् अनुतिष्ठेत् एवञ्च ब्राह्मणकर्तृकयज्ञादीनां यज्ञादयः ब्राह्मणकर्तृकयज्ञादयः अब्राह्मणेन अनुष्ठातुं न शक्यन्ते अतः अर्थात् ब्राह्मणानामेव अधिकारः इति पर्यवस्यति इति चेत् तथा न वक्तव्यं सर्वथापि त एव उभयलिङ्गात् इति सूत्रे अन्यत्र विहितानामेव यज्ञादीनां विविदिषा वाक्ये फलविशेषसम्बन्धविधिः न अपूर्व यज्ञादिविधि इति व्यवस्थापितत्वेन प्राप्तयज्ञाद्यनुवादेन एकस्मिन् वाक्ये कर्तृरूपगुणविधि फलसम्बन्धविधिश्च इत्युभयविधानात् वाक्यभेदापत्तेः किमस्ति प्राप्ते कर्मणि नानैको विधातुं शक्यते गुणः अप्राप्ते तु विधीयन्ते बहवोऽपि एकयत्नतः इति मीमांसकन्यायः नाम प्राप्तम् एकम् उद्दिश्य अनेकविधानं यदि कुर्वन्ति तर्हि वाक्यभेदः भवति नाम तत्र इदमस्ति किमस्ति इदानीं दध्ना जुहोति अद्भिर्जुहोति इति वर्तते पैसा जुहोति दध्ना जुहोति इति वर्तते तत्र किं भवति प्रथमतः होमः प्राप्तः यावज्जीवम् अग्निहोत्रं जुहुयात् इत्यनेन वाक्येन अग्निहोत्रहोमः प्राप्तः तादृशप्राप्तम् अग्निहोत्रहोमम् उद्दिश्य दध्ना जुहोति इति एकः विधिः
पयसा जुहोति इति अपरः विधिः इति विधिवाक्यद्वयं जातं तत्र। अगत्य तत् स्वीकर्तव्यमेव भवति तत्र। भवतु सः अन्यः विचारः। इदानीं प्रकृते किं स्यात् इत्युक्तौ सर्वथापि त एव उभयलिङ्गात् नाम प्रकृते किं भवेत् इति प्रथमतः चिन्तयामः। प्रकृते किं स्यात् इत्युक्तौ अत्र सर्वथापि त एव उभयलिङ्गात् इत्यस्मिन् अधिकरणे किञ्चिदुक्तं। किमिति? नित्यार्थत्वेन नाम यावज्जीवत्वेन विहितानां नित्यानामेव कर्मणां नाम नित्यानां वा अन्येषां वा कर्मणां नाम तत्तत्फलोद्देशेन विहितानामेव कर्मणाम् अत्र विद्यार्थत्वं केवलं विधीयते अस्मिन् वाक्ये। इतोपि एकवारं वदामि, किञ्चित् श्रमः स्यात्। किं भवति तत्र अयं विचारः आगतः। किमिति? यावज्जीवम् अग्निहोत्रं जुहुयादिति अग्निहोत्रादिकं विहितम्। इदानीं प्रकृते विविदिषा वाक्ये यज्ञेन दानेन तपसा अनाशकेन इति ज्ञानार्थत्वेन कर्माणि अग्निहोत्रादीन्येव विधीयन्ते। इदानीमत्र संशयः, यावज्जीवम् अग्निहोत्रं जुहुयादित्यत्र विहितम् अग्निहोत्रं भिन्नं, विद्यार्थत्वेन विधीयमानम् अग्निहोत्रं भिन्नम् इति वा, उभयमपि एकमेव वा इति तत्र संशयः आगतः। संशये सति तत्र निर्णयः कः कृतः? तथा नास्ति। द्विविधं कर्म किमपि नास्ति। यत् नित्यविधिना विहितम् अग्निहोत्रं यद्वर्तते तस्यैव अग्निहोत्रस्य केवलम् अत्र फलसम्बन्धविधानं क्रियते। नाम अन्यत्र विहितस्य कर्मणः ज्ञानोद्देशेन यदि अनुष्ठानं तर्हि तस्य ज्ञानं फलं परम्परया भवति इति अत्र फलसम्बन्धमात्रं विधीयते इत्युक्तम्। अपूर्वकर्मविधिः नूतनकर्मविधिः कोऽपि नास्ति इत्युक्तं तस्मिन् अधिकरणे। एवञ्च किमागच्छति अत्र? अन्यत्र प्राप्तं कर्म उद्दिश्य नाम वाक्यान्तरे प्राप्तं कर्म उद्दिश्य कर्मम् इति न उक्तं, वाक्यान्तरे प्राप्तं कर्म उद्दिश्य फलसम्बन्धः विधीयते। विद्यार्थत्वरूपफलसम्बन्धः विधीयते। विद्यार्थत्वरूपफलसम्बन्धवत् अत्र ब्राह्मणकर्तृकत्वमपि विधीयते इति वक्तव्यं प्रकृते पूर्वपक्षी अभिप्रायानुसारेण। इदानीं प्राप्तकर्मोद्देशेन विद्यार्थत्वं ब्राह्मणकर्तृकत्वम् इत्युभयविधाने वाक्यभेदः स्यात्। वाक्यभेदः महान् दोषः इति पूर्वमीमांसकैः परिगण्यते। अतः अत्र उभयविधानं न क्रियते। राजाराजसूयेन इत्यत्र तु नूतनमेव कर्म विधीयते। राजकर्तृकराजसूययागस्य विशिष्टस्य विधानं वर्तते। तत्र राजसूययागः पृथक् न प्राप्तः, अप्राप्तत्वात् विशिष्टविधानं तत्र सम्भवति। यथा सोमेन यजेत इत्यत्र सोमविशिष्टयागविधानं, तद्वत् राजकर्तृकराजसूययागविधानं तत्र सम्भवति। प्रकृते तु तथा न सम्भवति। अपूर्वकर्मणः विधानाभावात् प्राप्तकर्मोद्देशेन उभयविधानं न सम्भवति, केवलफलसम्बन्धः एव वक्तव्यः। अतः ब्राह्मणानामेव इति नियमः अत्र नास्ति। भवतु अवगम्यते खलु? अग्रे गच्छामि। नापि राजसूयवाक्ये राज्ञः कर्तृतया विधेयत्वाभावपक्षे राजपदसंभिव्याहारमात्रात् विशिष्टकर्तृकत्वलाभवत् इह वाक्याभेदाय कर्तृतया ब्राह्मणविधानेपि ब्राह्मणपदसमभिव्याहारमात्रेण ब्राह्मणकर्तृकत्वलाभात् तदधिकारपर्यवसानम् इत्युपपद्यते इति। भवतु कश्चन क्लेशः जातः। भवतु अत्र किमुच्यते? इदानीं राजसूयवाक्ये किमस्ति? राजकर्तृकराजसूययागविधिः इति केचन नाङ्गीकुर्वन्ति। किं वदन्ति? स्वाराज्यिकामोद्देशेन राजसूययागविधानम् इत्येव। राजकर्तृकराजसूययागविधानम् इति नास्ति। किन्तु राजपदसमभिव्याहारमात्रेण तत्र राज्ञः एव अधिकारः इति अर्थः लभ्यते। नाम स्वाराज्यकामनाम् उद्दिश्यैव
तत्र राजसूययागविधानं राजपदसमभिव्याहारात् राज्ञः एव अधिकारः इति पर्यवस्यति। एवं प्रकृतेपि विद्याकामनाम् उद्दिश्य यज्ञादीनां विधानम् अथवा प्राप्त प्राप्त यज्ञादिकर्मोद्देशेन विद्यार्थत्वविधानं भवतु नाम तत्र ब्राह्मणकर्तृकत्वविधिर्मास्तु, वाक्यभेदः स्यात् खलु, किन्तु ब्राह्मणपदसमभिव्याहारमात्रेण ब्राह्मणानामेव अधिकारः इति सिद्ध्यति। तथा कुतो न स्यात् इति चेत् तदधिकारे पर्यवसानम् उपपद्यते इति चेत् अन्यत्र त्रैवर्णिकाधिकारिकत्वेन क्लिप्तानाम् इहापि त्रैवर्णिकाधिकारात्म विधीयमानानां यज्ञादीनां त्रैवर्णिकाधिकारत्वस्य युक्ततया विधि संसर्गहीन ब्राह्मणपद संभिव्याहार मात्रात् अधिकार संकोचा असंभवेन ब्राह्मणपदस्य यथा प्राप्त विद्याधिकार मात्रोपलक्षणत्व औचित्यात्। अन्ततो गत्वा इदमेव वक्तव्यं किमिति तत्र ब्राह्मणशब्देन ब्राह्मणपदं त्रैवर्णिकानाम् उपलक्षणम् इति नास्ति। ब्राह्मणः इत्युक्तौ नाम ब्रह्मज्ञान नाम ब्रह्मज्ञानी अथवा तस्यैव नाम विविदिशन्ति इति वर्तते खलु। विविदिशन्ति इति क्रियापदं वर्तते। क्रियापदस्य नाम तत् क्रियाकर्तृत्वेन ब्राह्मणपदग्रहणं नाम ब्राह्मणाः इत्युक्तौ ब्रह्मज्ञानं ये इच्छन्ति ते ब्राह्मणाः इति प्रकृते ग्रहणम्। एवञ्च यथा प्राप्त विद्याधिकारी मात्रोपलक्षणत्वौचित्यात्। अधिकारः नाम इच्छा इत्यर्थः। एवञ्च यथा प्राप्त या विद्येच्छा एवञ्च विद्येच्छा मात्रपरत्वं ब्राह्मणपदस्य। ये ब्रह्मज्ञानम् इच्छन्ति नाम ब्रह्मज्ञानेच्छवः अनेन नाम एतैः कर्मभिः ब्रह्मज्ञानं प्राप्तुम् इच्छन्ति इति। नाम तत्र आवृत्तिः इति वद् भाति, किन्तु तथा नास्ति। ब्राह्मणाः इति कर्तृवाचकं पदं, विविदिशन्ति इति क्रियावाचकं पदम्, अतः आवृत्तिः कोऽपि नास्ति। भवतु प्रकृते समाधानं तु वक्तव्यं खलु। ब्राह्मणपद संभिव्याहारमात्रेण ब्राह्मणानाम् अधिकारः इत्युक्तौ तथा नास्ति। अत्र किमुक्तम्? अन्यत्र वाक्यान्तरे प्राप्तानां कर्मणाम् अत्र विद्यार्थत्वमात्रं केवलं विधीयते, विद्यासाधनत्वमेव केवलं विधीयते इत्युक्तं खलु। अपूर्व यागविधानं किमपि नास्ति। विहितानामेव यागानां विद्यार्थत्वं विद्यासाधनत्वं केवलम् उच्यते इति। सम्यक्। इदानीं विद्यासाधनत्वम् इत्यत्र इदं ज्ञातव्यं भवति। नाम अन्यत्र वाक्यान्तरे प्राप्तानां कर्मणां विद्यासाधनत्वम् इत्युक्तं खलु। अन्यत्र प्राप्तानां तेषां कर्मणां अधिकारिणः अपि उक्ताः खलु। तत्र के अधिकारिणः उक्ताः? त्रैवर्णिकाः उक्ताः। एवञ्च त्रैवर्णिकाधिकारी विशिष्टानां कर्मणाम् अनूद्यमानानां प्रकृतेपि विद्यार्थत्वपक्षेपि त्रैवर्णिकाधिकारकत्वमेव युक्तम्। युक्तमिति नास्ति, तथैव भवति। अन्यत्र वाक्यान्तरे त्रैवर्णिकाधिकारिकत्वेन प्रसिद्धाः ते यागाः विद्यार्थत्वपक्षेपि त्रैवर्णिकाधिकारिकाः एव भवन्ति। ब्राह्मणानामेव अत्र अधिकारः इति नियन्तुं न शक्यते। तदेव अत्र पश्यतु। अन्यत्र त्रैवर्णिकाधिकारिकत्वेन क्लुप्तानाम् इहापि त्रैवर्णिकाधिकारात्मविद्यार्थत्वेन विधीयमानानां यज्ञादीनां त्रैवर्णिकाधिकारत्वस्य युक्ततया विधिसंसर्गहीन ब्राह्मणपदसमभिव्याहारमात्रात् तत्र ब्राह्मणपदस्य विधिसम्बन्धः कोऽपि नास्ति, केवलं श्रवणमात्रेण वर्तते। एवञ्च विधिसंसर्गहीन, संसर्गः नाम सम्बन्धः, विधिसंसर्गहीन ब्राह्मणपदसमभिव्याहारमात्रात् अधिकारसङ्कोच असम्भवेन, अधिकारसङ्कोचः अत्र कर्तुं न शक्यते।
एवञ्च ब्राह्मणपदस्य यथा प्राप्त विद्याधिकारमात्रोपलक्षणत्व औचित्यात् इति। एवञ्च अयं विचारः अवगतः खलु? अत्र केवलं मीमांसा मुखेन विचारं कृत्वा अन्ततो गत्वा स एव निर्णयः कृतः त्रैवर्णिकानाम् अधिकारः विद्यार्थकर्मसु इति। अवगतश्चेत् अग्रे गच्छामि। अवगतम्। इदानीम् अपशूद्राधिकरणविचारः इदानीम् आगच्छति। तदेव पश्यामः। ननु विद्याधिकारिमात्रोपलक्षणत्वे शूद्रस्यापि विद्यायाम् अर्थित्वादिसम्भवेन तस्यापि विद्यार्थकर्माधिकारप्रसङ्गः इति चेत् अवगतम्। ब्राह्मणपदस्य विद्याधिकारिमात्रोपलक्षणत्वम् इत्युक्तम्। एवञ्च येषां विद्याकामना वर्तते तेषाम् अत्र अधिकारः इत्युक्तं भवति। तर्हि शूद्रस्यापि विद्यायाम् अर्थित्वसम्भवेन तस्यापि विद्यार्थकर्माधिकारप्रसङ्गः इति चेत् न अध्ययनगृहीत स्वाध्यायजन्य तदर्थज्ञानवतः एव वैदिकेष्वधिकारः। तत्र अस्माभिः उक्तं खलु अध्ययनगृहीत स्वाध्यायः नाम वेदराशिः। अध्ययनगृहीतः यः वेदराशिः तादृशवेदराशिजन्य अर्थज्ञानवतः एव वैदिककर्मसु अधिकारः, न सर्वेषाम्। इत्यपशूद्राधिकरणे अध्ययनवेदवाक्यश्रवणादि विधुरस्य शूद्रस्य विद्याधिकारनिषेधात्। इदानीं किमस्ति? अपशूद्राधिकरणं नाम अस्माकम् अपशूद्राधिकरणं न, पूर्वमीमांसायाम् अपशूद्राधिकरणं। तत्र इदमेव उक्तम्, अध्ययनविधिसिद्धा विद्या नास्ति इति कृत्वा शूद्राणां वैदिककर्मसु अधिकारो नास्ति इति तत्र उक्तम्। न शूद्राय मतिं दद्यादिति स्मृतेः आपाततोऽपि तस्य विद्यामहिमावगत्युपाय संभवेन तदर्थित्वा अनुपपत्तेश्च तस्य विद्यायाम् अनधिकारात् इति। अत्र आपाततः प्रश्नः नाम केवलं तत्र वाक्यान् दृष्ट्वा अयं प्रश्नः। क्वचिदेवं मनुधर्मशास्त्रे मनुस्मृतौ इदं श्रूयते, न शूद्राय मतिं दद्यात्, नाम शूद्राय किमपि न बोधयेत्, ज्ञानं न दातव्यम् इति क्वचित् केवलं तावन्मात्रं यदि गृह्यते तर्हि अयम् अर्थः लभ्यते, किमपि न बोधनीयम् इति। एवञ्च कोऽपि किमपि न बोधयति शूद्राय, सः स्वयमपि न पठति। एवञ्च विद्यामहिमां सः ज्ञातुं न प्रभवति। विद्यामहिमां न जानाति चेत् विद्यायां कथम् अर्थित्वं स्यात् खलु? इदानीं स्वर्गस्य महिमां यदा जानाति तर्हि स्वर्गमिच्छति। यदि स्वर्गः नाम कः इत्येव न जानाति तर्हि कः स्वर्गमिच्छति? कोऽपि नेच्छति खलु। एवमेव विद्याविषयक नाम एतद् निरतिशयानन्दं ब्रह्म तत्प्राप्तौ विद्यासाधनम् इत्यस्मिन् विषये यदि तस्य ज्ञानं न स्यात् तर्हि विद्यां कथम् इच्छति? एवञ्च विद्यार्थित्वमपि तस्य वक्तुं न शक्यते इति केचित् पक्षः। अन्ये त्वाहुः। अपशूद्राधिकरणसारः अत्र आगच्छति। शूद्रस्यापि अस्त्येव विद्यार्थकर्माधिकारः, तस्य वेदानुवचन अग्निहोत्राद्यसम्भवेपि कण्ठोक्त सर्ववर्णाधिकार श्रीपञ्चाक्षर मंत्रराज विद्यादि जप पापक्षय हेतु तपोदान पाकयज्ञादि संभवात् वेदानुवचन भवतु। तत्र किमस्ति? कण्ठोक्त सर्ववर्णाधिकार नाम एतेषां वर्णानां अस्मिन् कर्मणि अधिकारः, नाम ब्राह्मणानाम् इदं कर्तव्यं, क्षत्रियाणाम् इदं कर्तव्यं, वैश्यानाम् इदं कर्तव्यं, शूद्राणाम् इदं कर्तव्यम् इति प्रत्येकं वर्णधर्माः बोधिताः खलु। एवञ्च कण्ठोक्ताः ये तदीयवर्णधर्माः तत्र तु अधिकारः वर्तते एव, तस्य विद्यार्थत्वं सम्भवति।
किञ्च श्रीपञ्चाक्षर मंत्रराज श्रीपञ्चाक्षर मंत्रराज विद्यादि पापक्षय हेतुः नाम श्रीपञ्चाक्षरी इत्युच्यते खलु पुराणादि प्रसिद्धः श्रीपञ्चाक्षरी मंत्रजपः तादृश मंत्रजपादिकमपि कर्तुं प्रभवन्ति उपदेशादिकमपि दीयते एवञ्च तादृश मंत्रजपादिकं कृत्वा चित्तशुद्धिं सम्पादयितुं प्रभवन्ति एवञ्च तदेव मंत्रजपादिकमेव विद्यार्थं कर्म तेषां किञ्च तपः दानं पाकयज्ञः इत्यादि इत्यादि बहवः धर्माः तेषामपि सन्ति पापक्षय हेतवः तत्र क्वचित् एवमपि श्रूयते पाकः इति शूद्राणामेव वस्तुतः धर्मः इति नाम तत्र महान्तः पाकाः भवन्ति खलु समारम्भादिषु तत्र शूद्राणां तत्र नाम तैरेव कर्तव्यम् इति यथा मङ्गलवाद्यादिकं तैरेव क्रियते मृदङ्गादि नाम तद्वत् पाकादिकमपि तैरेव कर्तव्यम् इति क्वचित् श्रूयते किन्तु तथा न ज्ञायते इदानीं शिष्टाचारोऽपि तथा न दृश्यते भवतु एवञ्च अत्र किम् उच्यते पापक्षय हेतु तपोदान पाकयज्ञादि संभवात् वेदानुवचनेन यज्ञेन दानेन इत्यादि पृथक् कारक विभक्ति श्रुतेः तत्र किमस्ति वेदानुवचनेन यज्ञेन दानेन इति पृथक् पृथक् तत्र तृतीया श्रुतिर्वर्तते पृथक् पृथक् तृतीया श्रवणात् किं ज्ञायते दानेन इति पृथक् ग्रहणमस्ति खलु दानशब्देन शूद्रवर्णप्रसिद्धानां दानानां ग्रहणं कर्तुं शक्यते एवञ्च शूद्रवर्णप्रसिद्धानां दानानामपि विद्यार्थत्वं वाक्ये उक्तम् एवञ्च अत्र वाक्ये दानसामान्यस्य विद्यार्थत्वम् उक्तमिति कृत्वा शूद्राणामपि अस्ति एव अधिकारः किञ्च विधुरादीनां विद्यार्थ जपदानादिमात्रानुष्ठान अनुमतेश्च वेदानुवचनादि समुच्चय अनपेक्षणात् नाम केचन एवं वदन्ति वेदानुवचनेन यज्ञेन दानेन तपसा अनाशकेन इति सर्वं मिलित्वा एव चतुष्टयं वर्तते वेदानुवचनेन यज्ञेन दानेन अनाशकेन तपसा इति चत्वारः धर्माः उक्ताः तत्र एतत् चतुष्टय समुचित नाम चतुष्टयं मिलितं सदेव समुचितं सदेव विद्यार्थत्वेन उपयुज्यते एवञ्च मिलितस्यैव यदि विद्यार्थत्वं तर्हि केषां विद्यार्थकर्मसु अधिकारः भवति गृहस्थानामेव विद्यार्थकर्मसु अधिकारः वक्तुं शक्यते ब्राह्मणानां दानादिकं नास्ति यज्ञदानादिषु अधिकार ब्रह्मचारिणां वेदाध्ययनमेव व्रतं यज्ञदानादिषु अधिकारो नास्ति एवञ्च वानप्रस्थादीनामपि यज्ञदानादिषु अधिकारो नास्ति च गृहस्थानामेव विद्यार्थकर्मसु अधिकारः इति तत्र पर्यवस्यति तर्हि इदानीं ब्रह्मचारिणां गतं विधुरादीनां गतं किन्तु विधुरानुष्ठितकर्मणां विद्यार्थत्वम् अङ्गीकृतं खलु पूर्वं सा चर्चापि आगता सूत्रभाष्येपि तदुक्तम् अतः समुच्चयपक्षः न ग्राह्यः पृथक् पृथक् कारकविभक्तिश्रवणात् वेदानुवचनेन वा यज्ञेन वा दानेन वा तपसा वा कथञ्चित् केनापि कर्मणा सत्त्वशुद्धिसम्पादनपूर्वकं विद्यां सम्पादयेत् इत्येव तत्र विधिः इति अवगतं खलु अग्रे गच्छामि अनुष्ठान अनुमतेश्च वेदानुवचनादि समुच्चय अनपेक्षणात् न च शूद्रस्य विद्यायाम् अर्थित्वासम्भवः तत्र उक्तं खलु न शूद्राय मतिं दद्यादित्यनेन मतिनिषेधात् मतिनिषेधात् इत्युक्तौ बोधनं न कर्तव्यम् इति निषेधात् नाम कथञ्चिदपि शूद्रः विद्यामहिमां ज्ञातुं न प्रभवति अतः तस्य विद्यायाम् अर्थित्वं न सम्भवति इति यदुक्तं तन्नास्ति श्रावयेत् चतुरो वर्णान् कृत्वा ब्राह्मणम् अग्रतः इत्यत्र श्रावयेत् चतुरो वर्णान्
चतुरो वर्णान् श्रावयेत् कृत्वा ब्राह्मणो अग्रतः इति वर्तते। एवञ्च चतुर्णामपि नाम चत्वारः अपि वर्णेषु चतुर्षु अपि वर्णेषु विद्यमानाः सर्वेपि विद्यामहिमां ज्ञातुं प्रभवन्त्येव इति इतिहासपुराणश्रवणे चातुर्वर्ण्य अधिकारस्मरणेन पुराणाद्यवगत विद्यामाहात्म्यस्य तस्यापि तदर्थित्वसम्भवात्। एवञ्च पुराणादिश्रवणे इतिहासपुराणादिश्रवणे अधिकारः वर्तते, तद्वशादेव विद्यामहिमां ज्ञातुं प्रभवति। इदानीं योगवासिष्ठग्रन्थः वर्तते, महान् ग्रन्थः। तत्र सर्वमपि सर्वत्रापि विद्याप्रशंसा वैराग्यप्रशंसा एव वर्तते। तद्बलात् विद्यायाम् इच्छा न भवति वा? अवश्यं भवति। तत्रैव नास्ति। यं कमपि पुराणं स्वीकरोतु, सर्वत्रापि अद्वैतप्रतिपादनं एवञ्च अद्वैततत्त्वस्य ज्ञाने अथवा नाम तत्र अद्वैततत्त्वज्ञाने विद्यायामपि प्रशंसा तत्र वर्तते एव। एकं निमेषं भवतु। एतावत्पर्यन्तम् अवगतं खलु? एवञ्च इतिहासपुराणश्रवणद्वारा तस्य विद्यासामर्थ्यम् अवगम्यते, तेन विद्यार्थित्वं सम्भवति। भवतु न शूद्राय मतिं दद्यात् इति निषेधः वर्तते इत्युक्तम् इति चेत् इति स्मृतेश्च तदनुष्ठान अनुपयोगी अग्निहोत्रादि कर्म ज्ञान दान निषेधपरत्वात्। इदानीं यत् नाम यस्मिन् वैदिके कर्मणि नाम यत् वैदिकं कर्म शूद्रस्य अपेक्षितं नास्ति, नाम शूद्रेण यद् वैदिकं कर्म न क्रियते तद् ज्ञानापेक्षा शूद्रस्य नास्ति। इदानीं कञ्चन नाम नाम तत्तद् आश्रमकर्म तत्तद् वर्णप्रयुक्तं कर्म तस्य भवति। इदानीं तम् आनीय पुरतः संस्थाप्य इदानीं ज्योतिष्टोमप्रकरणम् उपदिशामि इति कञ्चन आदाय उपदिश्यते चेत् कः लाभः भविष्यति? सः श्रुत्वा किं कर्तुं प्रभवति खलु? इदानीम् अत्र भवति खलु, इदानीं भवन्तः सर्वेपि संस्कृतमार्गे प्रविष्टाः। इदानीं भवन्तं स्थापयित्वा तत्र अहं फिजिक्स् वदामि, फिजिक्स् बोधयामि अथवा मैथमेटिक्स् सामान्यं चेत् भवतु, नाम सामान्यं सर्वैरपि ज्ञातव्यमेव, किन्तु यत् अतीव निगूढं वर्तते तत्सर्वं नाम मैथमेटिक्स् मध्ये यद् निगूढं, फिजिक्स् मध्ये यद् निगूढं तत्सर्वम् इदानीं बोधयिष्यामि इत्युक्तौ उपयोगो नास्ति। भवद्भिः यद् ज्ञातव्यं तदेव ज्ञातव्यम्, अन्यद् ज्ञातव्यम् इत्यपेक्षा नास्ति। दूषयन्ति च गुरवः, तत्सर्वं कुतः, यदपेक्षते तत् पठतु इत्येव खलु वदन्ति। तद्वदेव शूद्राणां यदनुपयुक्तं तद्विषयकज्ञानदानम् एव निषिद्धम्। एवञ्च तत्त्वादि नाम पुराणप्रोक्ततत्त्वाद्युपदेशस्तु तत्र न निषिद्धः, तादृशज्ञानदानं तु न निषिद्धं। तदेव पश्यतु, न शूद्राय मतिं दद्यात् इति स्मृतेश्च तदनुष्ठान अनुपयोगी अग्निहोत्रादि कर्मज्ञानदान निषेधपरत्वात्। अन्यथा नाम ज्ञानसामान्यदाननिषेधः यदि, तर्हि तस्य स्ववर्णधर्मस्यापि अवगत्युपाया संभवेन शूद्रश्चतुर्थो वर्णः एकजातिः तस्यापि सत्यमक्रोधः शौचम् आचमनार्थे प्रक्षालनम् एवैके श्राद्धकर्म मृत्यभरणं स्वदारा तुष्टिः परिचर्या च उत्तरेषाम् इत्यादि तद्धर्म विभाजक वचनानाम् अननुष्ठानलक्षण अप्रामाण्यापत्तेः। भवतु यदि ज्ञानसामान्यदाननिषेधः तर्हि तदीयवर्णाश्रमधर्मणाम् उपदेशोऽपि कर्तुं न शक्यते खलु। एवञ्च शूद्रः स्ववर्णाश्रमधर्मान् अपि ज्ञातुं न प्रभवति,
ज्ञातुं न प्रभवति चेत् अनुष्ठातुमपि न प्रभवति। तथा सति किं भवति? तादृशवाक्यानाम् अननुष्ठापकत्वलक्षणम् अप्रामाण्यं स्यात्। अतः ज्ञानसामान्यनिषेधो नास्ति, अनुपयुक्तभागविषयकज्ञानदाननिषेधः एव। न चैवं सति अपशूद्राधिकरणस्य निर्विषयत्वं स्यात्। पुनः अत्र आनीतम् इति चेत् तस्य न शूद्रे पातकं न शूद्रे पातकं किञ्चित् न च संस्कारम् अर्हति इत्यादि स्मृतेः गुरूपसदनाख्य विद्याङ्गोपनयेन संस्कारविधुरस्य शूद्रस्य सगुणविद्यासु निर्गुणविद्यासाधन वेदान्तश्रवणादिषु च अधिकारनिषेधपरत्वात् निर्गुणविद्यायां शूद्रस्यापि विषयसौन्दर्यप्रयुक्त अर्थित्वस्य निषेद्धुमशक्यत्वात् अविधेयायाञ्च तस्यां तदतिरिक्त अधिकार अप्रसक्त्या तन्निषेधा योगाच्च। अवगतम्। एवञ्च अपशूद्राधिकरणे किमुक्तम्? इदानीं भवतां प्रश्नः अपि स एव आसीत् खलु इतः पूर्वं, तदेव अत्र आगतं। न शूद्रे पातकं किञ्चित् न च संस्कारम् अर्हति इति मनुशास्त्रे एव वर्तते। उपनयनादिसंस्कारः तस्य कुतः नापेक्षते इत्युक्तौ न शूद्रे पातकं किञ्चित्, पातकाभावात् निमित्ताभावेन नैमित्तिकस्य संस्कारस्यापि अभावः। यदि अशुद्धिर्भवति तदा एव संस्कारः कर्तव्यः। न शूद्रे पातकं किञ्चित् न च संस्कारम् अर्हति इत्यादि रीत्या संस्कारादिकं नोक्तम्। एवञ्च गुरूपसदनाख्य विद्याङ्गोपनयन संस्कारविधुरस्य उपनयनादिकं किमपि नास्ति इति कृत्वा वैदिकेषु सगुणविद्यादिषु तस्य अधिकारो नास्ति। किञ्च निर्गुणविद्यासाधन वेदान्तश्रवणादिष्वपि वैदिकत्वादेव अधिकारो नास्ति। तथापि विद्यायां परम् अधिकारः वर्तते एव। अवगतम्? वेदान्तश्रवणे अधिकारो नास्ति, किन्तु विद्यायाम् अधिकारस्तु वर्तते। निर्गुणविद्यायां शूद्रस्यापि विषयसौन्दर्यप्रयुक्त अर्थित्वस्य निषेद्धुमशक्यत्वात् अविधेयायाञ्च तस्यां तदतिरिक्त अधिकार अप्रसक्त्या तन्निषेध अयोगाच्च। आचार्य विषयसौन्दर्यप्रयुक्तम् अर्थित्वं नाम किं किम्? विषयसौन्दर्यप्रयुक्तम् अर्थित्वम् इत्युक्तं खलु तत् विषयसौन्दर्यप्रयुक्त अर्थित्वं नाम किम् इति खलु? विषयः नाम इदानीं फलं, फले यत् सौन्दर्यं वर्तते, रमणीयता, तां रमणीयतां दृष्ट्वा अर्थित्वम् इदं मे भवतु इति अर्थित्वं, तदेव अधिकारः। अत्र निर्गुणविद्यायाम् अधिकारः इत्युक्तौ कः इत्युक्तौ निर्गुणविद्यायाः यत् फलं वर्तते ब्रह्मप्राप्तिः, तद् ब्रह्मप्राप्तिः निरतिशयानन्दरूपं, निरतिशयानन्दरूपा ब्रह्मप्राप्तिः तत् साधनं ब्रह्मज्ञानम् इति ज्ञात्वा विषयसौन्दर्यप्रयुक्त अर्थित्वं, विषयसौन्दर्यवशात् ब्रह्मज्ञाने अर्थित्वम् इच्छा भवति, तदेव विद्यार्थित्वम्। एतादृशविद्यार्थित्वमेव निर्गुणविद्यायाम् अधिकारः। एतदतिरिक्त अधिकारः तत्र कोऽपि नास्ति। विद्यायाम् इच्छा एव अधिकारः। तदेव अस्ति खलु जिज्ञासा मुमुक्षा इत्येव तत्र अधिकारविशेषणम्। एतदतिरिक्तं किमपि नास्ति। एवञ्च अर्थित्वस्य निषेद्धुमशक्यत्वात् अविधेयायाञ्च तस्यां, नाम इच्छा विधातुं न शक्यते। भवतः इच्छा न भवेत्, इच्छा भवति, न भवेत् इत्युक्तौ इच्छा अपगच्छति इति वक्तुं न शक्यते। एवञ्च निषेद्धुमशक्यत्वात् शूद्रस्यापि अस्त्येव अधिकारः इति। प्रश्नस्य समाधानम् आगतं खलु? अवगतं वा अयं विषयः? आम् आचार्य, अभवत्। भवतु। तर्हि अत्र स्थापयामः। इदानीम् इतः आरभ्य नूतनः कश्चन विषयः आगच्छति। नाम निर्गुणविद्यायाम् अधिकारः अस्ति इत्युक्तं, किन्तु अयम् अधिकारः मुख्याधिकारो वा गौणाधिकारो वा इति किञ्चित् विचारः अत्र आगच्छति। एवं चलति, तत्र मध्ये कुत्रापि ब्रेक् न भवति, तथा गच्छति प्रवाहवत्। भवतु, अत्र स्थापयामः, श्वः पश्यामः पुनः। भवतु। अस्तु आचार्य, नमो नमः।
यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां तां सा